ते ध्यानयोगानुगता अपश्यन् त्वामेव देवीं स्वगुणैर्निगूढा। त्वमेव शक्तिः परमेश्वरस्य मां पाहि सर्वेश्वरि मोक्षदात्री। देवात्मशक्तिश्रुतिर्वाग्गीता महर्षिलोकस्य पुरः प्रसन्ना। गुहा परं व्योम सदः प्रतिष्ठा मां पाहि सर्वेश्वरि मोक्षदात्री। परास्य शक्तिः विविधैव श्रूयते श्वेताश्ववाक्योदित देवि दुर्गे। स्वाभाविकी ज्ञानफलक्रियादे।